किमुक्तम् यत् प्रत्ययः अपि भवति खप् प्रत्ययः अपि भवति अनन्तरं छ प्रत्ययः अपि भवति इति। तर्हि एकैकस्य वयं पश्यामः। तत्र वर्ण उदाहरणत्रयं तत्र अस्ति। मद्वर्ग्यः, मद्वर्गीणः, मद्वर्गीयः इति त्रिधा तत्र अस्ति। तत्र रूपमस्ति। तत्र प्रथमं तु किमस्ति मद्वर्ग्यः, मद्वर्ग्यः इति शब्दः भवति। मद्वर्गे भवः इत्यर्थे किं भवति? मद्वर्गे भवः इति तत्र यत् प्रत्ययः भवति। यत् प्रत्ययः भवति चेत् मद्वर्ग्यः। पुनः किमस्ति? छ प्रत्यय ख प्रत्ययः भवति चेत् ईन आदेशः मद्वर्गीणः। छ प्रत्ययः भवति चेत् ई आदेशः भवति मद्वर्गीयः। इति रूपत्रयं भवति। प्रक्रिया तु समाना अस्ति, वक्तव्यं नास्ति। यत् प्रत्ययः भवति तत्र सर्वत्र यस्य इति च इति आकारलोपः। ख प्रत्ययः भवति चेत् ईन आदेशः, अनन्तरं छ प्रत्ययः चेत् ई आदेशः। कुत्रापि आदिवृद्धिविषयः नास्ति। अशब्दे इति किम् इति प्रश्नः। अर्थशब्द अर्थात् वर्णरहित इति। तर्हि तस्य उत्तरं तत्र शब्द वर्णाः भवन्ति चेत् एवं भवति। कवर्गीयो वर्णः, तत्र वर्णविशेषः भवति। यत्र वर्णविशेषः नास्ति, वर्णविशेषः नाम अक्षराणि शब्दः, तन्नास्ति चेत् अत्र एवं न भवति। यत्र वर्णविशेषः भवति तत्र तु किं भवति? छ प्रत्ययः एव भवति, अन्ये प्रत्ययाः न भवन्ति। यदा कवर्गीणः, कवर्ग्यः इत्यादि प्रयोगाः सामान्यतः न भवन्ति इत्यर्थः। कवर्गीयः इति भवति, कवर्गीणः इत्यादि प्रयोगः न भवति। कवर्ग्यः इत्यादि। अग्रिमं सूत्रं कन् प्रत्यय विधायकं सूत्रं। कन् कन् प्रत्यय विधायकं सूत्रं। कर्णललाटात् कन् अलङ्कारे इति अस्ति। कर्णललाटात् कन् अलङ्कारे। कर्णशब्दः, ललाटशब्दः, तत्र यदा अलङ्काररूपेण स्थापयति तस्मिन् अर्थे कन् इति प्रत्ययः भवति। कन् प्रत्ययः भवति अलङ्कारे अर्थे। कर्णे तथा ललाटे च किं भवति? कर्णे च ललाटे च कर्णललाटात् कन् अलङ्कारे इति त्रिपदं सूत्रम्। कर्णललाटात् कन् अलङ्कारे, कर्णललाटात् कन् अलङ्कारे। तत्र भवः इति तत्र शेषे तद्धिताः। सूत्रार्थः कथं भवति? कर्ण शरीरावयवाच्च इति यतोः अपवातः इति अस्ति। तत्र कर्णे ललाटे वा भवः अलङ्कारः इत्यर्थे कन् प्रत्ययः भवति। कर्णशब्दात् ललाटशब्दात् च। कर्णे ललाटे भवः अलङ्कारः इत्यर्थे कर्ण ललाट शब्दाभ्यां कन् इति प्रत्ययः भवति। तत्र पश्यतु, कर्णे कर्णे भव इति अर्थे, कर्णे भव इत्यर्थे कर्णिका इति शब्दः। कर्णिका, कर्णिका इत्युक्ते कर्णे भव अलङ्कारः। कर्णे यः कोऽपि अलङ्कारं स्थापयति कर्णिका इति। ललाटे यः अलङ्कारः स्थापयति सः तु ललाटिका इति भवति। तर्हि कर्ण कन् कर्ण क इति अवशिष्यते। कर्ण क यस्य चेति अकारलोपे पुनः किं भवति? कथं भवति? प्रत्ययस्तात् पूर्वस्य इदाप्यस्तुपः इति सूत्रेण अकारस्य स्थाने इकारादेशः भवति। स्त्री प्रत्ययः अस्ति खलु,
स्त्रीप्रत्ययः भवति चेत् तत्र किं भवति अकारस्य स्थाने इकारादेशः भवति स्त्रीप्रत्ययप्रकरणं पश्यतु किं सूत्रम् अचाद्यतष्टापु इति भवत्येव टापु प्रत्ययः कर्णिका इति स्त्रीलिङ्गार्थं तदनन्तरं पुनः प्रत्ययस्तात् कात् पूर्वस्य इदाप्यसुपः इति एकं सूत्रमस्ति कुत्र सप्तमाध्यायस्य तृतीयपादे तत्र किं भवति एतेन सूत्रेण किं भवति कर्णिका इति भवति कर्ण शब्दस्य अकारस्य इकारादेशः भवति कर्णिका इति भवति ललाटिका इत्यत्रापि एवमेव भवति ललाटे भव इति ललाटिका अन्य सर्वं समानं तत्रापि एवमेव आकारस्य ललाट इति अकार टकार उत्तर अकारस्य स्थाने किं भवति तत्र इकारादेशः अग्रिमं सूत्रं तस्य व्याख्यान इति च व्याख्यातव्य नाम्नः इति यस्य कस्यापि व्याख्यानं करणीयं तर्हि तस्य नाम किं वदति व्याख्यातव्यम् इति वदति यस्य व्याख्यानं करणीयं तद् व्याख्यातव्यं व्याख्यातव्यस्य कश्चन नाम भवति व्याख्यातव्य विषयस्य कश्चन नाम भवति यदा उदाहरणं व्याख्यातव्यस्य विषयस्य नाम भवति सुप् सुप् इत्यस्य व्याख्यानं करणीयं तिङ् इत्यस्य व्याख्यानं करणीयं कर्ता इत्यस्य व्याख्यानं करणीयं तर्हि तद् व्याख्यातव्यम् अस्ति तर्हि व्याख्यातव्यस्य नाम्नः व्याख्यानम् इत्यर्थे तस्य व्याख्यानम् इत्यर्थे सुप् सुप् इति व्याख्यातव्य विषयः व्याख्यातव्य नाम सुप् तर्हि तस्य व्याख्यानम् इति सुपः व्याख्यानम् इत्यर्थे सुपां व्याख्यानम् इत्यर्थे तस्मात् शब्दात् प्रत्ययः भवन्ति इत्यर्थः यदा तदेव तस्य व्याख्यानम् इति च व्याख्यातव्य नाम्नः इति तत्र सूत्रार्थः तत्र एवं भवति अनुवृत्ति शेषे अनुवृत्ति नास्ति शेषाधिकारे भवति शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे अत्र भवन्ति तर्हि तस्य आशयः नाम पश्यतु अत्र विवरणं दत्तमस्ति व्याख्यायते अनेन इति व्याख्यानः ग्रन्थः व्याख्यानः नाम व्याख्यायते अनेन इति व्याख्यानः ग्रन्थः करणे लुट् तस्य व्याख्यानम् इति विग्रहे व्याख्यातव्य ग्रन्थ प्रातिपदिकात् इति अर्थात् यस्य व्याख्यानं करणीयं तद् व्याख्यातव्यं तर्हि व्याख्यातव्य ग्रन्थ प्रातिपदिकात् षष्ट्यन्तात् भव इत्यर्थे च सप्तम्यन्तात् यथा विहितं षष्ट्यन्तात् भव इत्यर्थे च सप्तम्यन्तात् यथा विहितं प्रत्ययाः स्युः इत्यर्थः तत्र भवः इत्यर्थे तत्र उभयतापि भवति षष्ट्यन्तात् भव इत्यर्थे च षष्ट्यन्तादपि भवति भव इत्यर्थे च सप्तम्यन्तात् यथा विहितं प्रत्ययाः स्युः इत्यर्थः तर्हि तस्य एवमस्ति किं किं भवति षष्ठी समर्थ प्रातिपदिकात् षष्ट्यन्त व्याख्यानं तत्र षष्ट्यन्त शब्दः भवति यदा सुपां यदा उदाहरणेन स्पष्टं भवति तत्र सप्तमी समर्थ व्याख्यातव्य नामवाची शब्दात् भवार्थे यथा विहित प्रत्ययाः भवन्ति तद् उदाहरणेन स्पष्टं करिष्यामि तत्र पश्यतु तत्र सुप् अस्ति तिङ् अस्ति कृत् अस्ति एते सर्वे व्याख्यानयोग्य विषयाः प्रातिपदिकाः एतेभ्यः व्याख्यानं यदा अभिधेयं भवति तर्हि तत्र औत्सर्गिकः अण् प्रत्ययः भवति यदा पश्यतु अत्र
औत्सर्गिकः अण् भवति सौप सौपो ग्रन्थः इति अस्ति तत्र पश्यतु कथमस्ति इति सुप् सुपां व्याख्यानो ग्रन्थः इति अस्ति सुपां व्याख्यानो ग्रन्थः तत्र व्याख्यातव्यमस्ति सुप् तर्हि सुपां व्याख्यानो ग्रन्थः इति व्याख्यानार्थे किं भवति व्याख्यानो ग्रन्थः इत्यर्थे किं भवति अण् प्रत्ययः भवति व्याख्यानः नाम ग्रन्थः तत्पूर्वमेव अहम् उक्तवान् व्याख्यानो नाम ग्रन्थः व्याख्यायते विव्रियते अनेन इति व्याख्यानः ग्रन्थः तर्हि सुपां व्याख्यानः किं भवति सौपः ग्रन्थः सौपः ग्रन्थः इति भवति सुप् इति शब्दः सुप् सुपः सुप् शब्दात् अण् प्रत्ययः भवति सुप् शब्दात् अण् प्रत्ययः भवति आदिवृद्धि भवति सौप् अ सौप सुप्रत्यय विसर्गे सौपः ग्रन्थः इति भवति सौपः ग्रन्थः तिङ् भवति चेत् तैङः इति भवति तिङ् तैङ् भवति तिङ् इति भवति चेत् तिङां किं भवति तत्र तिङां व्याख्यानं न तिङां व्याख्यानः ग्रन्थः इति तिङां व्याख्यानः ग्रन्थः इति तैङः कृतां व्याख्यानः ग्रन्थः इति कार्तः कृतां व्याख्यानः ग्रन्थः इति कार्तः इति तावत्पर्यन्तं षष्ठी विषयः जातः अर्थात् व्याख्यानः ग्रन्थः पुनः तत्र भवार्थेऽपि भवति तदेव चकारग्रहणेन भवार्थोऽपि तत्र भवति चकारबलेन तर्हि तस्यापि एकम् उदाहरणम् उक्तं सुप्सु भवम् इति सौपम् इति पुनः सुप्सु भवम् इत्युक्ते सुप्पु प्रत्ययेषु भवम् इत्यर्थे किं भवति सुप्सु भवम् इत्यर्थे सुप् शब्दात् भव इति अण् प्रत्ययः भवति सुप् शब्दात् अण् प्रत्ययः भवति तर्हि किं भवति सौपम् इति रूपं भवति समानमस्ति तत्र केवलं सुप्सु भवम् इति नपुंसकलिङ्गमस्ति इति कृत्वा तत्र सौपम् इति सुप्रत्ययादेशे पूर्वरूपे सौपम् इति तावदेव अस्ति तत्र वक्तव्यं तर्हि तस्य व्याख्यान इति च व्याख्यातव्य नाम्नः इति व्याख्यातव्य नाम्नः तस्य व्याख्यानमिति प्रत्ययाः भवन्ति चकारबलेन तत्र भवम् इत्यर्थेऽपि तत्र भवति इत्युक्ते षष्ट्यन्तप्रातिपदिके षष्ट्यन्तशब्दादपि अत्र प्रत्ययाः भवन्ति सप्तम्यन्तशब्दादपि अत्र प्रत्ययाः भवन्ति षष्ट्यन्तशब्दात् व्याख्यानम् इत्यर्थे भवति सप्तम्यन्तशब्दात् भव इत्यर्थे भवति इत्याशयः तस्य बहुवचो अन्तोदात्तात् ठञ् बहुवचो अन्तोदात्तात् ठञ् प्रत्यय विधायकं सूत्रं बहुवचः द्वि अधिक अचः यस्मिन् शब्दे भवन्ति तादृश शब्दाः बहुवचः बहवः अचः सन्ति अस्मिन् इति बहुवच् अनन्तरम् अन्तोदात्त शब्दः बहुवच् भवेत् सः शब्दः अन्तोदात्त अपि भवेत् तादृश शब्दात् किं भवति तादृश शब्देभ्यः तत्र तत्र शास्त्रं तद्विधायकं शास्त्रम् इत्यर्थे किं भवति तस्य व्याख्यानं तत्र भवो वा इत्यर्थे ठञ् प्रत्ययः भवति तस्य व्याख्यानम् अथवा तस्य व्याख्यानः तत्र भवो वा इत्यर्थे बहुवच् अन्तोदात्त प्रातिपदिकेभ्यः ठञ् प्रत्ययः भवति इत्यर्थः बहुवच् अन्तोदात्त प्रातिपदिकेभ्यः
ठञ्प्रत्ययः भवति। तर्हि अत्र उदाहरणमस्ति, पश्यतु। षत्वणत्विकः इति उदाहरणं। षत्वणत्विकः इति तत्र व्याकरणस्य एव शब्दाः तत्र उदाहरणरूपेण दत्ताः। षत्वणत्विकः इति किं भवति अत्र? षत्वणत्वयोः विधायकं शास्त्रम्। षत्वणत्वयोः विधायकं शास्त्रम्। षत्वणत्वम् षत्वणत्वम् षत्वणत्वयोः विधायकं शास्त्रम् इत्यर्थे षत्वणत्व इति शब्दः। षत्वणत्व शब्दात् किं भवति? तस्य व्याख्यानं भवति इत्यर्थे वा षत्वणत्विक इति ततः किं भवति? ठञ् प्रत्ययः भवति। ठञ् प्रत्ययः भवति चेत् इक आदेशः भवति, आदिवृद्धिः भवति। तर्हि शात्वणत्विकः इति रूपं भवति। शात्वणत्विकः इति रूपं भवति। आदिवृद्धिः भवति षत्वणत्व इति शब्दम् आदिवृद्धि शात्वणत्व इक शात्वणत्व इक यस्य इति अकारलोपः शात्वणत्विक इति रूपं भवति। सुप्रत्ययरुत्ते विसर्गे शात्वणत्विकः ग्रन्थः इत्यर्थः। अत्र यस्मिन् ग्रन्थे षत्वस्य अनन्तरं नत्वस्य विवरणं करोति इति एकः। अथवा षत्वे भवं नत्वे भवम् इति तस्मिन् अर्थेपि शात्वणत्विक इति भवति। अस्तु, समय वयम् अत्र तिष्ठामः इदानीं।